येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रोत्राहन्ति च निर्गुण्य महर्षिभिरहर्षिगं योऽस्तूयमानोऽप्यगुणो विदुर्विजयतेतराम्। वयमिदानीम् आरम्भं कुर्मः। कानिचन दिनानि वर्गाः न जाताः किञ्चित् अनारोग्यकारणेन। पुनरपि इदानीं वयं पुनः अग्रे सरामः। श्रुवन्द्योरारुः इति सूत्रम् अस्माभिः अन्तिमवर्गे दृष्टवन्तः। तस्य विवरणं कृतम्। श्रुवन्द्योरारुः इति शरारुः वन्दारुः इति उदाहरणद्वयमपि अस्माभिः दृष्टम्। तदनन्तरम् अग्रिमं सूत्रम् इदानीं वयं पश्यामः। भियः कृक्लुकनौ इति अग्रिमं सूत्रम्। तत्र भियः इति अस्ति। भियः इत्युक्ते भीधातोः इत्यर्थः। भीधातोः प्रत्ययद्वयं विधीयते तच्छील तद्धर्म तत्साधुकारिषु अर्थेषु। प्रत्ययद्वयं किं किं? कृ अनन्तरं क्लुकन् इति प्रत्ययद्वयं विधीयते। कृ प्रत्ययः क्लुकन् प्रत्ययः इत्युक्ते तच्छील तद्धर्म तत्साधुकारिषु अर्थेषु कर्तर्थे भीधातोः कृ अथवा क्लुकन् प्रत्ययः स्यात् इत्यर्थः। तत्र एतदेव भीधातोः कृ क्लुकन् एतौ स्तः तच्छीलादिषु अर्थेषु इत्यर्थः। कित्वात् न गुणः। तत्र किं भवति इत्युक्ते तत्र कृ इत्यत्र ककारस्य संज्ञालोपः भवति, तर्हि रु इति अवशिष्यते। क्लुकन् इत्यत्र ककारस्यापि लोपः भवति, नकारस्यापि लोपः भवति, तर्हि किं? लुक इति अवशिष्येत। तर्हि कृ इत्यत्र अनुबन्धलोपानन्तरं रु इति अवशिष्येत। क्लुकन् इत्यत्र अनुबन्धलोपानन्तरं लुक इति अवशिष्येत इति तत्र नियमः अस्ति। एकवारं काशिकां पश्यामः। काशिकायां पश्यामः वयं सूत्रार्थं पश्यामः। अत्र पश्यतु, निभीभये अस्मात् धातोः तच्छीलादिषु कर्तृषु कृ क्लुकनौ प्रत्ययौ भवतः इति। भीरुः भीलुकः। तत्र इतोपि एकः वार्तिकमपि अस्ति। इतोपि एकः प्रत्ययः अपि भवति कृकन्। कृकन्नपि वाच्यः इति एकं वार्तिकमपि अस्ति। अर्थात् प्रत्ययत्रयं कृ क्लुकन् कृकन्नपि वाच्यः। भीधातोः कृकन् इति प्रत्ययः अपि भवितुम् अर्हति। कृकन् इति तत्र कृकन् इत्यत्र रुक इति अवशिष्येत। तत्र कृकन् इति भवति चेत् भीधातु कृकन् भवति चेत् ककार नकारयोः इत्संज्ञालोपः भवति, रुक इति अवशिष्येत। तर्हि रु लुक रुक इति त्रिप्रकारक प्रत्ययाः भवन्ति तत्र भीधातोः। तेन भीरुः भीरुकः भीलुकः इति रूपत्रयं भवति। यस्य भयं स्वभावः अस्ति, यस्य भयं स्वभावः अस्ति, बिभेति सः, तादृशः भीरुः इति प्रसिद्धः शब्दः। इति कृ प्रत्ययः भवति चेत् भीरुः इति शब्दः। क्लुकन् प्रत्ययः भवति चेत् भीलुकः इति शब्दः। कृकन् प्रत्ययः भवति चेत् भीरुकः
इति शब्दः भवति। एवं शब्दत्रयम् अनेन निष्पाद्यते। सिद्धान्तकौमुद्यां विशेषतया अर्थः दत्तः नास्ति। तर्हि वयं निभी भये इति अस्ति, तद् वयं जानीमः। धातुः अस्ति, कः धातुः? निभि भये। वयं जानीमः, इतः पूर्वं वयं दृष्टवन्तः, तेन कारणेन अत्र इदानीं तस्य आवश्यकता नास्ति। भी इति धातु, भी धातोः भी इति दीर्घधातुः अस्ति। भी इति अस्ति। भी धातोः प्रथमं कृ, कृ इति भवति। कृ इति भवति चेत् तत्र ककारस्य लोपः भवति। तर्हि ककारस्य लोपः भवति चेत् भी रु इति भवति, मिलित्वा तत्र प्रथमं रूपं भवति भीरु इति भवति। तस्मात् सुप्रत्यये ऋत्वे विसर्गे तत्र किं भवति? भीरुः इति रूपं भवति। इति प्रथमं रूपं भवति, तथा किमपि नास्ति। द्वितीयं रूपं किमस्ति? द्वितीयप्रत्ययः कः अस्ति? क्लुकन् इति प्रत्ययः अस्ति। भी धातोः क्लुकन् इति प्रत्ययः। क्लुकन् इति प्रत्यये किम् अवशिष्येत? लुक इति अवशिष्येत। लुक इति अवशिष्येत, मिलित्वा भीलुक इति भवति। तस्मात् सुप्रत्ययः, तस्मात् सुप्रत्यये ऋत्वे विसर्गे किं भवति? भीलुकः इति रूपं भवति। भीलुकः। तर्हि एतद्द्वयम् अभवत् एतेन सूत्रेण। वार्तिकं किमस्ति? कृकन् अपि वाच्यः इति वार्तिकं। कृकन् इति प्रत्ययः अपि भवति। तर्हि भी धातोः इतोपि एकः प्रत्ययः भवति, कृकन् इति प्रत्ययः भवति। कृकन् इति प्रत्ययः भवति, राइट? तर्हि किं भवति? कृकन् इत्यत्र किम् अवशिष्येत? उक, रुक इति अवशिष्येत न? रुक, रुक इति अवशिष्येत। तर्हि मिलित्वा किं भवति? भीरुक इति भवति। भीरुक इति भवति। तस्मात् सुप्रत्ययः, सुप्रत्यये ऋत्वे विसर्गे भीरुकः इति रूपं भवति। भीरुकः इति। सामान्यतः एतस्य विवरणम् एतावदेव अस्ति। तर्हि वयम् अग्रे गन्तुं शक्नुमः। एतत् सूत्रम् एतावदेव विवरणमस्ति तस्य। अग्रिमं सूत्रं किमस्ति? पठतु। स्तेषभासपिसकसो वरच् इति अग्रिमं सूत्रम्। सूत्रमस्ति स्तेषभासपिसकसो वरच्। वरच् प्रत्ययविधायकं सूत्रमस्ति। वरच् प्रत्ययविधायकं सूत्रम्। वरच् इत्यत्र वर इति अवशिष्येत। चकारस्य संज्ञालोपः भवति। तर्हि केषां धातूनाम् इत्यादि विषये वयं पश्यामः। तत्र इतः पश्यामः अग्रिमं सूत्रं स्तेष भास पिस कसो वरच्। स्था ईश भास पिस कस इति एते धातवः। के धातवः? स्ताश्च, ईशश्च, भासश्च, पिसश्च, कश्च। तेषां समाहारद्वन्द्वः स्तेषभासपिसकस् इति। तस्मात् स्तेषभासपिसकसः इति पञ्चम्यन्तशब्दः। वरच् इति प्रथमा एकवचनं। वरच् इति प्रथमा एकवचनं। तर्हि तत्र एतेभ्यः धातुभ्यः, पूर्वोक्तधातुभ्यः तच्छील, तद्धर्म,
तत्साधुकारेषु कर्तृषु अर्थे कर्तृर्थेषु किं भवति स्था ईश भास पिस और कस एतेभ्यः धातुभ्यः वरच् प्रत्ययः भवति इति स्थावर इत्यादि रूपाणि वयं जानीमः स्थावरः ईश्वरः भास्वरः पेस्वरः कस्वरः इत्यादि शब्दाः भवन्ति एते सर्वे शब्दाः वरच् प्रत्ययान्ताः शब्दाः यथा वयं शब्दान् जानीमः ईश्वरः इति शब्दः कः न जानाति तर्हि तत्र कः प्रत्ययः इति कः जानाति तर्हि एवं स्थावरः इति शब्दं वयं जानीमः परन्तु स्थावरशब्दस्य निष्पत्तिः कथं भवति इति वयं न जानीमः तेन कृदन्तप्रकरणस्य लाभः तत्र ष्ठागदिनिवृत्तौ ईश ऐश्वर्ये भासृदीप्तौ पिसृपेसृ गतौ कसगतौ एतेभ्यः तच्छीलादिषु कर्तृषु वरच् प्रत्ययो भवति इति काशिकायां विस्तरेण अर्थः दत्तः अस्ति ष्ठागतिनिवृत्तौ ईश ऐश्वर्ये भासृदीप्तौ पेसृ पिसृ गतौ धातुद्वयं कसगतौ एतेभ्यः तच्छीलादिषु कर्तृषु वरच् प्रत्ययः भवति इति सूत्रार्थः सिद्धान्तकौमुद्यां सूत्रार्थः विशेषतया न दत्तः सूत्रार्थः केन कारणेन इति वरच् प्रत्ययः भवति राइट वरच् प्रत्ययः भवति चेत् वयम् एकवारं पश्यामः किं तत्र कथं तस्य रूपाणि भवन्ति इति ष्ठागतिनिवृत्तौ इति वयं बहुवारं दृष्टवन्तः तिष्ठति तिष्ठतः तिष्ठन्ति इति वयं जानीमः तर्हि ष्ठा धातु अस्ति चेदपि प्रक्रियादशायां कथं भवति धात्वादेशस्य ठकारस्य सकारादेशः भवति तर्हि ठकारस्य एवं स्था इति भवति अनेन सूत्रेण वरच् प्रत्ययः वरच् प्रत्ययः भवति वरच् प्रत्यये चकारस्य लोपः भवति तर्हि अवशिष्यते वर मिलित्वा स्थावर इति भवति तस्मात् सुप्रत्ययः सुप्रत्ययस्य ऋत्वे विसर्गे स्थावरः इति रूपं भवति स्थावरः इति रूपं स्पष्टमस्ति सरलमस्ति स्था धातोः वरच् प्रत्ययः भवति चेत् स्थावरः इति रूपं भवति नेक्स्ट अग्रिमधातु कः अस्ति ईश ऐश्वर्ये ईश धातु इतः पूर्वं दृष्टवन्तः वा वयम् ईश ऐश्वर्ये इति धातु न ईश एतद् धातु अस्ति ईश धातु ऐश्वर्ये इति अस्ति ईष्टे ईशादे ईशते ईशिषे ईशाधे ईशद्वे ईशे ईश्वहे ईश्महे इति सिद्धरूपं भवति ईष्टे ईशाते ईशते इति धातु अस्ति ईश ऐश्वर्ये इति धातोः अर्थः ईश धातु प्रत्ययः वरच् वरच् मध्ये चकारस्य लोपः तर्हि ईशवर ईशवर इति स्थिते ईश्वर इति भवति ईश्वर मिलित्वा तस्मात् सुप्रत्ययः सुप्रत्ययस्य ऋत्वे विसर्गे ईश्वरः इति रूपं भवति ईश्वरः इति रूपं स्पष्टम् अग्रे गच्छामः भास्वरः धातुः भास्रदीप्तौ भास्रदीप्तौ इति धातु भास्रदीप्तौ इति धातु इतः पूर्वं दृष्टवन्तः भासते इतः पूर्वम्
अस्माभिः दृष्टम् इति भासते भासते भासेते भासन्ते भाससे भासेते भासध्वे भासे भासावहे भासामहे इति धातुः भासृधातुः भासृधातोः किं भवति वरच् वरच् तर्हि कः भासृ इति न भवति भास इति भवति भास इति भवति वर भास्वर इत्यस्य कः अर्थः प्रकाशितः भवति प्रकाशन स्वभावी इत्यर्थः सः भास्वरः अस्ति भास्वर दीप्ति इति प्रकाशितः प्रदीप्तः भवति तादृश स्वभावः शाइनिंग इत्यर्थः भास्वरः भास्वर शब्दात् सुप्रत्ययः सुप्रत्ययस्य पुनः रुत्वं पुनः तस्माद् विसर्गः तर्हि किं रूपं भास्वरः इति रूपं भवति भास्वरः भास्वरः इति रूपं भवति राइट अग्रे गच्छामः अग्रिमं किमस्ति तत्र पिसृगतौ पेसृगतौ धातुद्वयमस्ति पिसृगतौ इत्यपि अस्ति पिसगतौ इत्यपि अस्ति तर्हि भुवादि चूरादि अस्ति वयं भुवादिगणस्य पश्यामः एतत् पेसति पेसति इत्युक्ते गच्छति इत्यर्थः पेसति पेसतः पेसन्ति पेससि पेसथः पेसथ पेसामि पेसावः पेसामः नवीन धातुः अस्ति पिस पिसु पेसति इति धातु पिस्र इति मूलधातुः अस्ति परस्मैपदी धातुः सकर्मक धातुः अस्ति तर्हि तत्र किं भवति तत्र विशेषतया किमपि नास्ति पिस् धातुः भवति वरच् प्रत्ययः भवति अत्र एकं विशिष्टं नाम लघुपदगुणः भवति तावत् सत्यं न लघुपदगुणः भवति पिस् वर इति भवति पिसवर इति भवति चेत् पुगन्धलघुपदस्य सूत्रेण तत्र लघुपदगुणः भवति पेसवर इति भवति मिलित्वा पेस्वर इति भवति तस्मात् सुप्रत्ययः सुप्रत्ययस्य पुनः रुत्वं पुनः तस्य विसर्गः तर्हि पेस्वरः इति तत्र पेस्वरः इति भवति इतोपि एकः धातुः अस्ति कस कस कस्मिन् अर्थे अस्ति कसगतौ गत्यर्थे कसगतौ इति गत्यर्थ भुवादिगणे धातुः अस्ति कसति कसतः कसन्ति कससि कसथः कसथ कसामि कसावः कसामः इति सिद्धरूपमस्ति कसति कसतः कसन्ति गच्छति इत्यर्थः कसति इत्युक्ते प्रयोगः न्यूनः अस्ति तादृशप्रयोगाः अधिकाः न दृश्यन्ते तेन प्रयोगे अधिकतया न दृश्यते परन्तु अस्ति प्रयोगः एवमेव अस्यापि एवमस्ति कस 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 इति धातुः भवति कस धातोः एवमेव सेम् वर मिलित्वा कस्वर कस्वर तस्मात् सुप्रत्ययः सुप्रत्ययस्य रुत्वे विसर्गे तत्र पुनः किं भवति एवम् अभवत् कस्वरः इति भवति कस्वरः
तर्हि एतानि उदाहरणानि इदानीम् अत्र समाप्तानि। स्थावर, ईश्वर, भास्वर, पेस्वर, कस्वर इति तत्र सर्व उदाहरणानि इदानीम् अत्र यथायोग्यं तत्र वयं दृष्टवन्तः। यश्च यङः इति अग्रिमं सूत्रम्। यायावरः इति उदाहरणमस्ति। अहम् अस्मिन् सूत्रे किञ्चित् विवरणम् अधिकमस्ति। अहम् एतद् विवरणं स्किप् करोमि, केवलम् उदाहरणं वदामि। यदा पुनः महान् समयः भवति तस्य पृष्ठतः अन्ततो गत्वा तत्र अल्लोपः, तस्य स्थानिवत्वम् इत्यादि इत्यादि भिन्नभिन्नविषयाः तत्र चर्चिताः सन्ति। यदा समयं वयं पुनः यदा समयानुसारं तत् पश्यामः। कारणं तत्र अतोलोपः इति अचः परस्मिन् इति स्थानिवद्भावप्राप्तिः, तदनन्तरं नपदान्त इति सूत्रेण तस्य यलोपं प्रति स्थानिवद्भावनिषेधः, लोपोव्योर्वलि इति यकारलोपः, अल्लोपस्य स्थानिवत्वम् आश्रित्य अतोलोपे प्राप्ते वरेलुप्तं न स्थानिवत् इति किञ्चित् दीर्घविवरणमस्ति। तत् अनन्तरं पश्यामः, यदा समयानुसारं पश्यामः। प्रक्रियां दृष्ट्वा वयम् अग्रे गच्छामः इति मम भासते सद्य। समयानुसारं यदि जिज्ञासा भवति, वर्गोत्तरकाले वयम् एकवारं पुनः उपविशामः, एतत् सर्वं समाप्य यदा एतादृशं यत्किमपि मया स्किप् कृतं तत्सर्वं भवन्तः नोट् कृत्वा स्थापयन्तु। तदा एकदिनं येषां रुचिः अस्ति तस्मिन् दिने उपविशामः, तत्र वयं चर्चां कुर्मः। सद्य सूत्रं वदामि, सूत्रार्थं वदामि, उदाहरणं वदामि। मध्ये या चर्चा अस्ति तां चर्चाम् अहम् इदानीं त्यजामि। सूत्रमस्ति यश्च यङः इति सूत्रम्। यश्च यङः इति सूत्रमस्ति। तत्र यायावरः इति अस्ति शब्दः। यायावरः इत्युक्ते यः निरन्तरं भ्रमणं करोति सः यायावरः इत्युच्यते। यायावरः इति निरन्तरं यस्य भ्रमणस्वभावः अस्ति। या धातोः निष्पन्नः शब्दः या प्रापणे इति धातु। यः इति पंचमी एकवचनं, या धातोः इत्यर्थः। च इति अव्ययम्। यङः यङन्तात् इत्यर्थः। तच्छील, तद्धर्म, तत्साधुकारिषु वरच् प्रत्यय विधायकं सूत्रम्। पूर्वसूत्रात् वरच् इति अनुवर्तते। पूर्वसूत्रात् वरच् इति अनुवर्तते। कृत्विधिः। अत्र प्रत्ययः परश्च आद्युदात्तश्च धातोः वर्तमाने आक्वे तच्छील तद्धर्म तत्साधुकारिषु इति एते सर्वे अधिकाराः यथा पूर्वं प्रवर्तन्ते। तत्र यातेः यङन्तात् वरच् स्यात् इति सूत्रार्थः। या प्रापणे इति धातु। या प्रापणे इति धातोः यङन्तात् तच्छीलादिषु कर्तृषु वरच् प्रत्ययः भवति इति सूत्रार्थः। तत्र सामान्यरूपेण सूत्रार्थः काशिकायां दत्तः। एतत् सरलमस्ति, पश्यतु। या प्रापणे अस्माद् यङन्तात् तच्छीलादिषु कर्तृषु वरच् प्रत्ययः भवति इति उक्तम्। यङन्त या धातु, यङन्त या धातु अस्ति, अर्थात् यङ क्रियासमभिव्याहारे यङ धातोः एकाचः हलादेः क्रियासमभिहारे यङ इति सूत्रं सर्वदा स्मरतु। यङ प्रत्यय विधायकं सूत्रं। किं सूत्रम्? एकवारं स्मरतु। धातोः एकाचः क्रियासमभिहारे यङ इति सूत्रं हलादेः। तद् भवन्तः इतः पूर्वमपि अस्माभिः दृष्टं तत्। किमर्थं न आयाति? धातोरेकाचो इति वर्तते साक्षात्। तर्हि धातोः इति मुद्रणं करोमि चेत् न भवति वा? न न न, किमर्थं न? यथाक्षरं गन्तव्यं, यथाक्षरमेव गन्तव्यं। तर्हि धातोः इति सूत्रेण तु भाव्यं। स धातोः इति सूत्रं तु अस्ति एव।
नायाति पश्यतु काचित् समस्या अस्ति अत्र धकार एव जातः खलु। एवं वा ओ मम नेत्रदोषः अस्ति इदानीं मम उपनेत्रस्य समस्या भवति रैट् करेक्ट् करेक्ट् तत्र ह्रस्वः आगतः आसीत् ओ द्रष्टुं न शक्नोमि अहम् अन्धसा चलति धातोरेकाचो हलादेः क्रियासमभिहारे यङ् इति सूत्रमस्ति एतत् सूत्रं स्मरतु सर्वदा स्मरणीयं यङ् प्रत्ययविधायकं सूत्रं क्रियासातत्यं दर्शयति तत्र क्रियासमभिहारं दर्शयति वारं वारं पौनःपुन्यं दर्शयति एतद् बहुवारम् अस्माभिः धातोरेकाचो हलादे क्रिया समभिहारेयं धातोरेकाचो हलादे क्रिया समभिहारेयं अहम् अधिकं वक्तुं न शक्नोमि इति कृत्वा एतदेव रिपीट् कारितवान् तर्हि अत्र एतत् महत्त्वपूर्णं सूत्रमस्ति सर्वदा स्मरणीयं यङ् इति यङ् विधायकसूत्राणि अन्यानि सन्ति परन्तु मुख्य मूलभूतसूत्रम् एतदस्ति तेन कारणेन तर्हि अत्र सूत्रार्थ एतद् वयम् इदानीं प्रति गच्छामः यङ् यश्च यङः या प्रापणे इति तत्र जायावरः इति रूपं यातेः यङन्तात् वरच् स्यात् इति आतोलोपः तस्य अचः परस्मिन् इति स्थानिवद्भाव तद् विवरणं किञ्चित् पार्श्वे स्थापयामः यदा आवश्यकतानुसारं प्रक्रिया मध्ये यदा आवश्यकं तदहं वदामि प्रक्रिया किञ्चित् वयं मिलित्वा कुर्मः दीर्घप्रक्रिया भवति किञ्चित् दीर्घप्रक्रिया भवति या धातु प्रापणे इति वयं जानीमः इतः पूर्वमपि अस्माभिः दृष्टमस्ति या प्रापणे अदादिगणे अस्ति याति याति यातः यान्ति यासि याथः याथ यामि यावः यामः या धातु प्रक्रियां वदति वा कोऽपि या धातोः कः प्रत्ययः भवति यङ् प्रत्ययः यङ् प्रत्ययः भवति यङ् प्रत्ययः भवति चेत् अहं यङ् य इति मूलतः प्रत्ययः कथं भवति एवं भवति यङ् भवति चेत् या अनुबन्धलोपे य रैट् संज्ञोः इति कृत्वा किं भवति द्वित्वं भवति तर्हि या इति भवति द्वित्वं भवति अभ्यासस्य ह्रस्वः तर्हि या इति भवति दीर्घोकितः इत्यनेन दीर्घः दीर्घोकितः पुनः दीर्घः भवति या अने किं भवति क्षम्यतां या इति अभवत् तर्हि इदानीं किं भवति या इति अभवत् यायाय इति अभवत् यायाय इति भवति चेत् यश्च यङः इति सूत्रेण तत्र वरच् प्रत्ययः या वर रैट् यायाय वर इति जातं यायाय वर इति स्थिते तत्र किं भवति तत्र किमस्ति तत्र एवमस्ति यस्य हलः इति यकारलोपः तु अत्र न भवति कारणं तत्रैव सा चर्चा अस्ति अतोलोपः इति तस्य अचः परस्मिन् इति स्थानिवद्भावे प्राप्ते न पतान्त इति सूत्रेण यलोपं प्रति स्थानिवद्भावनिषेधात् लोपोव्योर्वलि इति यकारलोपः इति तत्र अस्ति तत्र लोपोव्योर्वलि इति सूत्रेण किं भवति यकारस्य लोपः भवति
लोपो व्योर्वलि इति सूत्रेण भवति। तदेव तत्र उक्तम्। आतो लोपः यस्य हलः इति यकारलोपः न भवति। आतो लोपः इति यकारस्य लोपः भवितुम् अर्हति। आतो लोपः इति कस्य लोपः भवितुम् अर्हति? आकारस्य लोपः भवितुम् अर्हति। शिष्ट यकारस्य लोपः लोपो व्योर्वलि इति भवितुम् अर्हति। तर्हि किं किं भवति इति पश्यामः वयम्। एकक्षणम्। या इति तिष्ठति, या पुनः तिष्ठति, अकारलोपः भवति, अनन्तरं यकारलोपः भवति। अकारलोपः भवति चेत् किं भवति? वर इति भवति। तदनन्तरं पुनः या लोपो व्योर्वलि इति सूत्रेण यकारलोपे वर इति भवति। एवं मिलित्वा किं भवति इदानीं? या वर इति भवति। यायावर इति भवति। तस्मात् सुप्रत्ययस्य ऋत्वम् अनन्तरं पुनः विसर्गः। यायावरः इति भवति। यायावरः तस्य तत्र अतोलोपः इति यः अकारलोपः भवति तस्य अचः परस्मिन् पूर्वविधौ इति स्थानिवद्भावप्राप्तिः भवति। स्थानिवद्भावप्राप्तिः भवति चेत् तत्र अकारः अस्ति इत्येव दृश्येत। स एव विषयः तत्र उक्तः अस्ति। न पदान्त इति सूत्रेण यलोपं प्रति स्थानिवद्भावनिषेधात्। तर्हि किञ्चित् तत्र चर्चा अस्ति। अस्तु नाम तदहम् इदानीं त्यजामि, अग्रे गच्छामः। यायावरः अद्य तावद् विवरणं कर्तुं मूड् नास्ति। पश्यामः वयं यदा कदाचित् समयानुसारं। वयं भवन्तः अपि पठन्ति चेत् अवगन्तुं शक्नुवन्ति। सन्धिविषयः तत्र आगतः अस्ति। अस्तु नाम अग्रिमं सूत्रं। तर्हि यायावरः इत्यस्य कः अर्थः? भ्रमणशीलः, वारं वारं भ्रमणं करोति इति, निरन्तरं भ्रमणं करोति इति, तादृशशीलवान्, तादृशः इत्यर्थः यायावरः। काव्ये कुत्रचित् काव्येषु सर्वं दृष्टमस्ति। यायावरः इति शब्दः प्रसिद्धः शब्दः अस्ति। अग्रिमं सूत्रम्। अग्रिमं सूत्रं किमस्ति? पश्यतु। भ्राजभासधुरविद्युदूर्जि प्रजुग्रावस्तुवः क्विप् प्रत्ययविधायकं सूत्रम्। इति सूत्रमस्ति। पुनरेकवारं सूत्रम् उच्चारणं बहु सरलमस्ति। के धातवः सन्ति? भ्राज, भास, धुर, विद्युत्, वि उपसर्गपूर्वक द्युत धातु न। विद्युत् इत्युक्ते विद्युत् इति धातु नास्ति, तत्र वि उपसर्गपूर्वक वि अस्ति। वि उपसर्गपूर्वक द्युत् दीप्तौ इति धातु। ऊर्जि प्रजु ग्रावस्तुवः इति अस्ति। ग्रावस्तुवः, ग्रावस्तुवः इत्युक्ते पाषाणखण्डः इत्याद्यर्थः। तत्र ग्रावन्, ग्रावन् पूर्वक ष्टुञ् धातु अस्ति। ष्टुञ् इति धातु। ग्रावन् शब्दपूर्वक ष्टुञ् इति धातु अस्ति। एवं एतेभ्यः धातुभ्यः क्युप् प्रत्ययः भवति। कस्मिन् अर्थे? तच्छील, तद्धर्म, तत्साधुकारिषु अर्थेषु इत्यर्थः। कृत् इति अनुवर्तते। अन्य विषयाः तु यथा पूर्वं प्रत्ययः परश्च, आद्युदात्तश्च, धातोः वर्तमाने,
त्वे तच्छील तद्धर्म तत्तात्कारिषु इत्यादि तत्सर्वं यथा पूर्वं भवति। तर्हि क्विप् प्रत्यय विधायकं सूत्रम्। क्विप् प्रत्ययस्य वैशिष्ट्यं नाम सर्वापहारी प्रत्ययः अस्ति। क्विप् सर्वापहारी प्रत्ययः भवति। किमर्थं? ककारस्य इत्संज्ञालोपः भवति, इकारस्यापि लोपः भवति, पकारस्यापि लोपः भवति, अवशिष्यते व इति अवशिष्येत। व इत्यस्य तस्यापि इत्संज्ञालोपः भवति। वेरपृक्तस्य इति सूत्रेण तस्य वकारस्यापि लोपः भवति। तर्हि अन्ततो गत्वा किम् अवशिष्येत? किमपि न अवशिष्येत। क्विप् इत्यत्र सर्वापहारी अस्ति। क्विप् प्रत्ययः सर्वापहारी प्रत्ययः भवति। तर्हि एतेभ्यः भ्राजादिभ्यः धातुभ्यः तच्छीलादिषु कर्तृषु क्विप् प्रत्ययः भवति इति सूत्रार्थः। सूत्रार्थं नोट् कर्तुं शक्नुवन्ति। पश्यतु, भ्राजादिभ्यः धातुभ्यः तच्छीलादिषु कर्तृषु, तच्छीलादिषु इत्युक्ते तच्छील तद्धर्म तद्धातुकारिषु क्विप् प्रत्ययः भवति इति सूत्रार्थः। सिद्धान्तकौमुद्यां तथा कोऽपि अर्थः दत्तः नास्ति। मनोरमायाम् अर्थः दत्तः अस्ति। मनोरमायाम् एतावत् विवरणमस्ति। प्राज भास दुर्विद्युत ऊर्ज एतेभ्यः अष्टभ्यः क्विप् तच्छीलादिषु कर्तृषु इत्यर्थः इति बालमनोरमा। बालमनोरमायाम् एतावत् अर्थः अस्ति। अत्रापि स्यात्। केवलं प्राज भास ध्रुवी द्युत ऊर्ज प्र जु ग्रावस्तु एभ्यः अष्टभ्यः क्विप् स्यात् तच्छीलादिषु कर्तृषु इत्यर्थः। इति मनोरमा। मनोरमायाम् एतावत् दत्तमस्ति। सूत्रार्थं मनोरमातः अपि भवन्तः नोट् कर्तुं शक्नुवन्ति। प्राज भास ध्रुवी द्युत द्युत ऊर्जि प्र जु ग्रावस्तु एभ्यः अष्टभ्यः क्विप् प्रत्ययः स्यात् इति कस्मिन् अर्थे? तच्छील तद्धर्म तत्साधुकारिषु कर्तृषु इत्यर्थः इति सूत्रार्थः भवति। सूत्रार्थः स्पष्टः जातः। तत्र इदानीम् एकैकम् उदाहरणम् अस्माभिः द्रष्टव्यमस्ति। तत्र प्रथमं तावत् किमस्ति? तत्र कः धातुः? भ्राज। भ्राज दीप्तौ इति धातुः। कस्मिन् अर्थे अस्ति भ्राज धातु? दीप्त्यर्थे। भ्राजृदीप्तौ इति अस्ति खलु। भ्राजृ दीप्तौ। भ्राजते भ्राजेते भ्राजन्ते, भ्राजसे भ्राजेते भ्राजध्वे, भ्राजे भ्राजावहे भ्राजामहे इति सिद्धरूपमस्ति। भ्राज धातु भ्राज धातोः एवं रूपम् अस्ति। आत्मनेपदी धातु अस्ति। तत्र वयं पश्यामः किमस्ति। अस्माकम् उदाहरणं किमस्ति पुस्तके? विभ्राट् इति उदाहरणमस्ति। विभ्राट् इति अस्ति। विभ्राट् इत्युक्ते वि उपसर्गपूर्वक भ्राज धातु। सत्यं? वि उपसर्गपूर्वक भ्राज धातु। तर्हि वि भ्राज धातु अस्ति। तस्मात् कः प्रत्ययः? क्विप् प्रत्ययः। राइट। तर्हि किं भवति? वि अनन्तरं भ्रा अनन्तरं ज विभ्राज इत्येव भवति खलु। ककारस्य लोपः इकारस्य उच्चारणार्थं
पकारस्य हलन्त्यमिति इत्संज्ञालोपः वेरपृक्तस्य इति सूत्रेण वकारस्य अपि लोपः वेः अपृक्तस्य इति तत्र बिभ्राज इति भवति इति बिभ्राज मिलित्वा किं भवति विभ्राज प्रातिपदिकम् एवं भवति न एवं प्रातिपदिकं भवति बिभ्राज इति प्रातिपदिकं तस्मात् कः प्रत्ययः सुप्रत्ययः सुप्रत्ययः तर्हि अग्रे किं भवति सोः लोपः अ? सोः लोपः भवति हल्याभ्यो सुप्रत्ययस्य हल्ङ्याभ्यो दीर्घात् इति वयं तत् प्रथमं कुर्मः रैट् बिभ्राज इति भवति सुप्रत्ययस्य लोपः भवति इदानीं भ्रश्च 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 सृजं भ्रश्च रजं भ्रश्च राजस्य सृजं रज यज राज भ्राज दशांशः इति सूत्रेण जकारस्य स्थाने किं भवति षकारः षकारादेशः भवति षकारादेशः भवति चेत् बिभ्रा सूत्रं किमस्ति व्रश्च भ्रश्च सृज मृज यच राज भ्राज छशां शः पूर्वमागतं सूत्रम् अस्माभिः चर्चितं सूत्रं तेन कारणेन इदानीं विशेषतया चर्चायाः आवश्यकता नास्ति इदानीं छलां जशोन्ते इति सूत्रेण तत्र किं भवति षकारस्य जस्त्वं भवति छलां जशोन्ते तर्हि विभ्राड् इति भवति जस्त्वं भवति षकारस्य जस्त्वं भवति चेत् विभ्राड् भवति विभ्राड् इति भवति इदानीम् एतस्य किं भवति विकल्पेन वावसाने इति सूत्रेण तत्र किं भवति तत्र वावसाने इति सूत्रेण तत्र चर्त्वं भवति चेत् विभ्राट् इति सूत्रं भवति इति उदाहरणं विभ्राट् इति रूपं भवति वावसाने इति चर्त्वं वैकल्पिकम् अस्ति तेन कारणेन विभ्राड् इत्यपि रूपमस्ति रूपद्वयं भवति किं किं विभ्राट् इत्यपि रूपमस्ति विभ्राड् इत्यपि रूपमस्ति तेन अहं तत्र ऑब्लिक् स्थापितवान् रूपद्वयं तत्र अस्ति विभ्राट् इत्युक्ते कः अर्थः विशेषं भ्राजते इति विभ्राट् विशेषेण भ्राजते चमकन प्रकाशितः भवति तादृश स्वभाववान् विभ्राट् इत्यर्थः अग्रे अग्रिमं किमस्ति इदानीं भवन्तः वदन्तु इदानीं भास्रदीप्तौ इति धातुः कः धातुः अस्ति भास्रदीप्तौ इति धातुः दृष्टमस्ति वा पूर्वं भासते भासते भासन्ते दृष्टमस्ति न इदानीमेव भासते भासेते भासन्ते दृष्टमस्ति रैट् ओके तर्हि वदतु भास् धातु कः प्रत्ययः भास् धातोः किप् प्रत्ययः अवशिष्यते सर्वलोपः भवति तर्हि भास् इति अवशिष्येत सुप्रत्ययः सुप्रत्ययस्य लोपः भवति सुप्रत्ययस्य लोपः भवति तर्हि भास् इति भवति सकारस्य पुनः ऋत्वे विसर्गे भाः इति भवति भाः इति रूपं भवति भासते इति न भासः न सुप्रत्ययस्य लोपः जातः भास इति अवशिष्येत सकारस्य ऋत्वे विसर्गे भाः इति भाः भासौ भासः इति भाः भासौ भासः भासं भासौ भासः भासाः भाभ्यां भाभिः इति सिद्धरूपं भवति भासा भासा भाभ्यां भाभिः इति सिद्धरूपं भवति तर्हि भाधाति इत्युक्ते समानार्थः बिभ्राट् अनन्तरं भाः
समानार्थे अस्ति। शीलमस्य। एवमेवम् अपरशब्दः अपि तादृशः एव अस्ति। कः धातुः अस्ति तत्र? धुर् धातुः। हाँ? धुर् इति धातुः। धुर्वि इति धातुः। ध्रुव धातु न? धुर्वि धुर्वि। हाँ, प्रक्रियायां किं भवति? धुर् इत्येव भवति। धुर्वी हिंसायाम् इति अस्ति। अस्मिन् धातौ औपदेशिकावस्थायां ह्रस्वः उकारः विद्यते न हि दीर्घः। पश्यतु अत्र। परन्तु प्रक्रियायां नित्यम् उपधायां च इत्यनेन किं भवति? अस्य दीर्घादेशः भवति, येन सर्वत्र दीर्घः उकारः एव श्रूयते। अतः अत्रापि अन्वेषणसौकर्यार्थं दीर्घेण उकारेण सह एव धातोः निर्देशः कृतः अस्ति। तर्हि मूलधातुः किमस्ति? ह्रस्वः अस्ति। ह्रस्वः धातुः अस्ति ध्रुवः, परन्तु प्रक्रियायां धूर्व इत्येव प्रयोगः भवति। तर्हि ध्रुवधातु, तर्हि ध्रुवधातु अस्ति चेदपि किं करणीयम् अस्माभिः इदानीं? क्विप्। ध्रुवधातु अस्ति खलु, ह्रस्वः अस्ति, तत्र धूर्वति इत्यत्र दीर्घः भवति, अन्यत्र नास्ति। अन्यत्र नास्ति। अन्यत्र किं भवति? वयं किं कुर्मः अत्र? र्वोरुपधायाः दीर्घैकः इत्यनेन दीर्घः। तत्र दीर्घः करणीयः भवति। तर्हि वयम् अत्र आरम्भे तु किं भवति? ह्रस्व एव भवति। ध्रुव इत्येव भवति, रैट्? ध्रुव इति धातु। ध्रुवधातोः कः अर्थः? हिंसा। हिंसा। हिंसा स्वभावी इत्यर्थः। ध्रुः इत्युक्ते ध्रुव। ध्रुवधातोः किप्। किप् सर्वलोपी। सर्वलोपी भवति चेत् केवलं ध्रुव इत्येव भवति। सुप्रत्ययः, सुप्रत्ययस्यापि लोपः भवति। सुप्रत्ययस्यापि लोपः भवति। अज्ञाभ्यो दीर्घः सुदिस्य फले। तर्हि किम् अवशिष्येत? तत्र किप् भवति, तत्र एवं भवति। राल्लोपः इति एकं सूत्रमस्ति। राल्लोपः, तेन किं भवति? अन्तिमवकारस्य लोपः भवति। तत्सूत्रमेकवारं पश्यामः। तदेकवारम् इतः पूर्वं चर्चायां न आगतमस्ति। एतत् सूत्रमस्ति राल्लोपः इति सूत्रमस्ति। भवन्तः नोट् कर्तुं शक्नुवन्ति। तत्र रेफात् उत्तरयोः च्वोः लोपः भवति क्वौ परतः छलादौ किङिति च परतः इति सूत्रार्थः अस्ति। षष्ठाध्यायस्य सूत्रमस्ति। रेफात् उत्तरयोः च्वोः चकारवकारयोः लोपः भवति क्वौ परतः किप् प्रत्यये परे छलादौ किङिति च परतः इति। तर्हि तत्र एतेन सूत्रेण किं भवति? ध्रुव इत्यस्य वकारस्य लोपः भवति। राल्लोपः इति सूत्रेण तत्र किं भवति? वकारस्य लोपः भवति। वकारस्य लोपः भवति चेत् किम् अवशिष्येत? धुर इति अवशिष्यते। धुर इति अवशिष्येत। एकक्षणम्, अहम् एकक्षणम् आगच्छामि। रैट्। हाँ, तर्हि किम् अभवत्? धुर। धुर इति स्थिते किं भवति अग्रे? र्वोरुपधायाः दीर्घैकः इति एकं सूत्रमस्ति। तत् सूत्रमपि वयं पश्यामः। तदपि नवीनं सूत्रमिव दृश्यते। किं सूत्रं भवति? र्वोरुपधायाः
एषा महती समस्या भवति मुद्रणं। सूत्रसङ्ख्यां स्मरति वा? ऋवोरुपधायाः दीर्घ इकः इति सूत्रमस्ति। र्वोरुपधाया दीर्घ इकः रेफान्तस्य वकारान्तस्य धातोः पदस्य उपधाभूतस्य इक् वर्णस्य दीर्घादेशः भवति इति सूत्रार्थः। पश्यतु, रेफान्तस्य वकारान्तस्य धातोः, अत्र धुर इति अस्ति, रेफान्तः अस्ति धातु, उपधाभूतस्य इक् वर्णस्य, उपधायाम् उकारः अस्ति, धुर इत्यत्र अन्तिमवर्णः ऋ, तदनन्तरं ततः पूर्ववर्णः उकारः इक् अस्ति, तस्य इकः किं भवति, इक् वर्णस्य दीर्घादेशः भवति इति सूत्रार्थः। अष्टमाध्यायस्य सूत्रम्, अष्टमाध्यायस्य त्रिपाद्यां सूत्रमस्ति, ऋवोरुपधायाः दीर्घ इकः इति सूत्रमस्ति। तर्हि अत्र पश्यतु, तत्र पश्यतु, अन्तिमं रेफः, ततः पूर्वम् उपधायाम् इक् उकारः, तर्हि तस्य किं भवति, दीर्घः भवति, तर्हि धूर इति भवति, धूर इति भवति। पुनः रेफस्य विसर्गः भवति, करवसानयोर्विसर्जनीयः इति, तर्हि धू इति अवशिष्येत, तस्माद् विसर्गः धूः इति रूपं भवति, धूः। स्पष्टं? ध्रुवधातोः किबन्धशब्दः अस्ति, धूः इति शब्दः। अग्रिमः शब्दः अस्ति, अग्रिम उदाहरणं किमस्ति, विद्युत्। धूः धुरौ अभवत् विद्युत् इति अस्ति। तत्र विद्युत् इति कथं भवति, विद्युत् इति वि उपसर्गपूर्वक किं भवति, द्युत दीप्तौ इति धातु। द्युतदीप्तौ इति धातु अस्ति। पश्यतु, द्योतते, विद्योतते विद्युत् इत्यादि कारकप्रकरणे वयं पठितवन्तः। किम् उदाहरणं तत्र पठितमस्ति, वृक्षमनु विद्योतते विद्युत्, वृक्षं प्रति अनुविद्योतते विद्युत्। किम् अस्ति सूत्रं, लक्षणेत्थं भूताख्यान लक्षणेत्थं भूताख्यान अनुर्लक्षणे इत्यत्रापि अनुर्लक्षणे इति सूत्रं। विद्योतते इति अस्ति, विद्युत् इति शब्दः, विद्युत्, द्युत् इति धातु, द्युत् दीप्तौ इति, वि उपसर्गं योजयति चेत् विद्युत् इति भवति। तत्र विद्युत् इति द्युत् दीप्तौ इति स्पष्टं। तर्हि वयं पश्यामः, वि उपसर्गः, वि उपसर्गपूर्वक द्युत धातु, वि उपसर्गपूर्वक द्युत धातु, तर्हि तस्मात् किं भवति, उपप्रत्ययः। सर्वलोपि विद्युत् इति भवति, अभवत् विद्युत्, किमपि नास्ति, सुप्रत्ययः, सुप्रत्ययस्य हल्ङ्याभ्यो दीर्घासुतिस्य पृक्तं हल् इति सूत्रेण लोपः, तर्हि विद्युत् अभवत्। प्रथम एकवचनं विद्युत्, विद्युत् सिद्धरूपं कथं भवति, विद्युत् विद्युतौ विद्युतः, विद्युत् विद्युतौ विद्युतः, विद्युत् विद्युतौ विद्युतः इति सिद्धरूपं भवति। अग्रिमशब्दः कः अस्ति, ऊर्क् इत्युक्ते बलवान् इत्यर्थः, ऊर्क् इत्युक्ते बलवान्। अस्मात् धातोः निष्पन्नः शब्दः ऊर्जी इति धातुः, बलप्रीडनार्थं। कस्मिन् अर्थे अस्ति ऊर्ज धातु, प्रायः बलप्रीणनयोः बलप्रीणनयोः इति भवति खलु।
ऊर्ज धातु कस्मिन् अर्थे भवति? बलप्राणनयोः बलप्राणनयोः ऊर्जयति उभयपदी अस्ति ऊर्जयति ऊर्जयतः ऊर्जयन्ति इत्यपि रूपमस्ति ऊर्जयते ऊर्जयते ऊर्जयन्ते इत्यपि रूपमस्ति तत्र बलप्राणनयोः इति अस्ति टु बि स्ट्रांग टु लिव् वित् एनर्जी टु विन् इत्यादिषु अर्थेषु अस्ति एतत् अत्यन्तम् आवश्यकमस्ति इदानीम् ऊर्जा बहु आवश्यकमस्ति अस्मिन् कालखण्डे अन्यथा वीक् भवति अहं गत एकसप्ताहं वीक् अभवं पुनः ऊर्जा सम्पादितवान् ऊर्क अभवम् इदानीं अस्तु प्रक्रियां पश्यामः किं धातु अस्ति ऊर्ज ऊर्ज धातु ऊर्ज धातोः किप् प्रत्ययः किप् प्रत्ययः पूर्वलोपः तर्हि ऊर्ज इत्येव भवति सुप्रत्ययः अग्रे सुप्रत्ययस्य लोपः भवति ऊर्ज इति सुप्रत्ययस्य लोपः भवति तर्हि किं भवति ऊर्ज इत्येव तिष्ठति ऊर्ज इति तिष्ठति चेत् तत्र किं भवति चकारस्य चोः कुः इति सूत्रेण तत्र कुत्वं भवति चोः कुः इति वयं जानीमः तेन किं भवति किं भवति कुत्वं भवति चेत् किं भवति गकारः भवति ऊर्ग इति भवति चोः कुः इति कुत्वं भवति चेत् ऊर्ग इति भवति अत्र किं भवति वावसाने इति सूत्रेण चर्त्वं भवति वावसाने इति चर्त्वं भवति चेत् ऊर्क इति भवति वैकल्पिकमस्ति खलु वैकल्पिकमस्ति इति कृत्वा यदि चर्त्व अभावपक्षे किं भवति जष्ट्वम् ऊर्ग इत्येव भवति इति रूपद्वयं भवति ऊर्क् इत्यपि रूपमस्ति ऊर्ग इत्यपि रूपमस्ति ऊर्क् कथं सिद्धरूपं भवति ऊर्क ऊर्जौ ऊर्जः ऊर्क ऊर्ग ऊर्जौ ऊर्जः इति सिद्धरूपं भवति ऊर्क अस्ति पुनः कः अस्ति धातुः अग्रिमधातुः कः अस्ति जुरुवयोहानौ न पुर् इति वर्तते पृ इति वर्तते पूः पूरौ पुरः तदपि पश्यामः वयं पूः इति धातु पूः इति प्रपालनपूरणयोः इति धातुः अस्ति खलु कः धातुः पालनपूरणयोः पृ इति एतत् धातुः अस्ति कारण मम डबल ऋकारः मुश्किल तेन अहं पिपर्ति इति अस्ति पश्यतु एवं धातुः भवति पृ धातुः अस्ति पृ धातोः पिपर्ति पिपर्तः पिपूर्तः पिपुरति पिपर्षि पिपूर्थः पिपूर्थ पिपर्मि पिपूर्वः पिपूर्मः पिपूर्मः इति तत्र पालनपूर्णयोः इति तत्र अस्ति एतस्यापि प्रक्रियां वयं दृष्ट्वा वयम् अत्र तिष्ठामः एकक्षणेन समाप्तं भवति धातुः कथा अस्ति कथमस्ति पृ इति धातुः अस्ति इप् सर्वलोपी पृ इत्यवशिष्यते इत्येव अस्ति तर्हि सुप्रत्ययस्य लोपः भवति खलु नै लोपः न भवति तत्र किप् भवति तत्र किं भवति किप् प्र मध्ये ऋकारस्य स्थाने ऋत धातोः इति सूत्रेण ऋत्वं भवति तं बाधित्वा तत्र किमपि एकमस्ति उत्वं भवति उदोष्ठ्यपूर्वस्य इति सूत्रमस्ति उदोष्ठ्यपूर्वस्य इति एकं सूत्रमस्ति तेन सूत्रेण किं भवति एकक्षणं दर्शयामि सूत्रं दर्शयामि
उदोष्ठ्यपूर्वस्य इति एकं सूत्रमस्ति। पश्यतु, यस्मिन् धातौ अन्ते दीर्घः ऋकारः अस्ति तस्मात् पूर्वः यः ओष्ठ्यवर्णः अस्ति तस्य धातोः ऋकारस्य उकारादेशः भवति इति अस्ति। यस्मिन् धातौ अन्ते दीर्घः ऋकारः अस्ति तस्मात् पूर्वः च ओष्ठ्यवर्णः अत्र अस्ति पु, तर्हि तस्य धातोः ऋकारस्य उकारादेशः भवति। उकारादेशः भवति चेत् किं भवति? प्र इत्यस्य स्थाने उत्वं पुर् रपरत्वं च भवति। उत्वं रपरत्वं च भवति चेत् किं भवति? पुर् इति भवति। पुर पुर इति भवति। पुर इति भवति। पुर इति भवति। पुर इति स्थिते पुनः इदानीं हल्ङ्यादिलोपः भवति। हल्ङ्यादिलोपः भवति। हल्ङ्यादिलोपः भवति चेत् सकारस्य सुप्रत्ययस्य लोपः भवति। पुर इति भवति। पुर इति भवति। तत्र पुनः यथा पूर्वं तत् वयं कृतवन्तः ऋवोरुपधायाः दीर्घैकः इति सूत्रेण यथा पूर्वं दृष्टवन्तः। तत्र किं भवति? पूर इति भवति। पूर इति भवति। तस्मात् रेफस्य विसर्गे पूः इति भवति। पूः इत्युक्ते कः अर्थः? यः पालनादिकं करोति, पालनं शीलः, पोषणं शीलः, सः पूः इत्युच्यते। पूः इति पालनं पोषणम् इत्यादिकं यः करोति सः पूः इति अस्ति। गुड्, उत्तमम्। एवं वयम् अत्र तिष्ठामः। इतोपि तत्र एका चर्चा आरभ्यते। एतत् दृशिग्रहणस्यापि अपकर्षात् जवतेः दीर्घः इति विषये वयं श्वः चर्चां कुर्मः। एतेन सह 3157 सूत्राणि समाप्तानि। अस्मिन् प्रकरणे 10 सूत्राणि इतोपि सन्ति। अस्मिन् सप्ताहे वयम् एतं प्रकरणं समापयितुं शक्नुमः। पूर्वकृतन्तप्रकरणम्। शान्तिमन्त्रेण अलङ्कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखं। ॐ शान्ति शान्ति शान्तिः। धन्यवादः।